हस्कणांशि नमस्कार. मी उमरजी वेदेश जगन्नाथन बोलतो. आमचे MDMS सर्व फ्रेंड्सांशी गुढीपाडवाच्या शुभेच्छा. टू ऑल माय फ्रेंड्स, माधवा फ्रेंड्स, आय एक्सटेंड माय गुढीपाडवा ग्रीटिंग्स. आता येऊन गुढीपाडवा पहिलं दिवस जरिंगो रामनवमी म्हणून पर्यंत 9 दिवस वसंत नवरात्री म्हणून सांगतील. हे टायमान ती शरद नवरात्री दोन्ही ती सुंदरकांड आमच्या महाभारतात पर्यंत अंत आहे ते सुंदरकांड पारायण उडद विशेष चौकट फल द्याचं. त्यासाठी आज मी रेकॉर्ड करायचं हे सुंदरकांड रेकॉर्ड करतो. 1:12 होईल. माय डिअर फ्रेंड्स, फेसबुक फ्रेंड्स, आय एम रेंडरिंग द सुंदरकांडम ऑफ महाभारत तात्पर्य बाय श्रीमद आनंद तीर्थ भगवत्पादाचार्य, दॅट इज मध्वाचार्य. दिस आय एम रिसेटिंग दिस सुंदरकांडम ऑन द ई ऑफ वसंत नवरात्री. वसंत नवरात्री फ्रॉम टुडे टू अप टू रामनवमी 9 days. This Vasanta Navaratri, and in even Sarad Navaratri also we can chant this, by which we will be getting all the benefits. Thank you very much. Sri Gurubhyo Namaha Harihi Om. Sri Paramagurubhyo Namaha Harihi Om. Sri Madananda Tirtha Bhagavat Padacharyebhyo Namaha Harihi Om. रामाय शाश्वत सुविस्तृ षड्गुणाय सर्वेश्वराय बलवीर्य महार्णवाय नत्वालि लंघयिषुरर्णवमुत्पपात निष्पीड्यतं गिरिवरं पवनस्य सूनुः चुक्षोभवारिधिरनुप्रयौच शीघ्रं यादौ गणैः सह तदीयबलाभिकृष्टः वृक्षाश्च पर्वतगताः पवनेन पूर्वं क्षिप्तोर्नवे गिरिरुदागमदस्य हेतोः शालोहरस्य गिरिपक्षविनाशकाले क्षिप्तोर्नवे समरुतोर्वरितात्मपक्षः हैमो गिरिः पवनजस्युतविश्रमार्थम् उद्भिद्य वारिधिमवर्धदनेकसानुगो नैवात्र विश्रमणमैच्छद विश्रमोऽसौ निःसीमपौरुषबलस्य कुतश्रमोऽस्य आश्लिष्य पर्वतवरं सददर्ज गच्छन् देवैस्तु नागजननीं प्रहिताम् वरेण जिज्ञासुभिर्निजबलं तव भक्षमेतु यद्यत्त्वमिच्छसि तदित्यमरोदितायाः हास्यं ब्रविश्य सपदिः प्रविनिःसृतोऽस्मात् देवानन्दयदुतः स्मृतमेषु रक्षन् दृष्ट्वा दुरः प्रणयितां बलमस्य चोग्रं देवाः प्रतुष्टु उरमुं सुमनोऽभिवृष्ट्यां तैराधृतः पुनरसौ व्यतैव गच्छन् छायाग्रहं प्रति ददर्श च सिंहिखाख्यं लङ्कावनाय सकलस्य च निग्रहे स्याः सामर्थ्यमप्रतिगतं प्रददौ विधातां छायामवीक्षपदसौ पवनात्मजस्य सोऽस्य शरीरमनुविश्य बिभेद चासु निःसीममात्मबलमित्यनुदर्शयानो हत्यैव तामपि विधातृवराभिगुप्तां लम्बे सलम्बशिखरे निपवतलङ्का प्राकाररूपगिरावतसञ्चुकोच भूत्वा बिडालसमितो निशितां पुरीं च प्राप्स्यन् ददर्श निजरूपवतीं सलङ्कां रुद्धो नयस्वत विजित्य ततां स्वमुष्टि पिष्टां तयानुमत एव विवेशलङ्कां मार्गमाणो बहिश्चान्तः सोऽशोकवनिकातले ददर्श सिंसुपावृक्ष मूलस्थितरमाकृतिं नरलोकविडम्बस्य जानन् रामस्य हृद्गतं तस्य चेष्ट
चेष्टानुसारेण कृत्वा चेष्टाश्च संविदं तादृक्चेष्टा समेताय अङ्गुलीयमुदात्ततः सीताया यानि शैवासन् आकृतेस्तानि सर्वसः भूषणानि द्विधा भूत्वा तान्येवासंस्तथैव च अथ चूडामणिं दिव्यं दातुं रामाय सा ददौ यद्यप्येत्तन्न पश्यन्ति निशाचरगणास्तु ते द्यूलोकचारिणः सर्वे पश्यन्तृषय एव च तेषां विडम्बनायैव दैत्यानां वञ्चनाय च पश्यतां कलिमुख्यानां विडम्बोऽयं कृतो भवेत् कृत्वा कार्यमिदं सर्वं विसङ्गः पवनात्मजहाम् आत्माविष्करणे चित्तं चक्रे मतिमतां वरहाम् अथ वनमखिलं दद्रावणस्यावलुम्प्य क्षितिरुखमिममेकं वर्जयित्वा सुवीरः रजनिचरविनाशं काङ्क्षमाणोति वेलं मुहुरतिरवनादीतोरणं चारुरोगम् अथ शृणोद्दशाननः कपीन्द्रचेष्टितं परं दिदेश किङ्करान् बहून् कपिर्निगृह्यतामिति समस्तसो विमृत्यवो वरधरस्य किङ्कराः समासदन्महाबलं सुरान्तरात्मनोऽङ्गजम् अशीतिकोटियूथपं पुरःसराष्ट्रकायुतम् अनेकहेति संकुलं कपीन्द्रमावृणोद्बलं समावृतस्ततायुधिः स ताडितश्च तैर्भृशं चकारतान् समस्तसस्थलप्रहारचूर्णितान् पुनश्च मन्त्रिपुत्रिकान् स रावणः प्रचोदितान् ममर्दसप्तपर्वतः प्रभान्वराभिरक्षितान् बलाग्रगामिनस्तथा स सर्ववाक्सुगर्भितान् निहत्य सर्वरक्षसान् तृतीयभागमक्षिणोत् अनुपमं हरेर्बलं निशम्य राक्षसाधिपः कुमारमक्षमात्मनः समं सुतं न्ययोजयत् स सर्वलोकसाक्षिणः सुतं सरैर्ववर्षकशितैर्वरस्त्रमन्त्रितैर्न चैनमभ्यचालयत् समण्डमध्यकासुक्तं समीक्ष रावणोपमं तृतीय एष चांसको बलस्य हीत्यचिन्तयत् निधार्य एव रावणः स राघवाय नान्यथा यदीन्द्रजिन्मया हतो न च स शक्तिरीक्षते अतस्थयो समो मया तृतीय एष हन्यते विचार्य चैवमासुतं पदोप्रहृह्य पुप्लुवे स चक्रमद्भ्रमातुरं विधाय रावणत्वजम् अबोधयद्धरातले क्षणेन मारुतीतनुहुं विजूर्णिते धरातले निजे सुते स रावणः निशम्य शोकतापितस्तद अग्रजं समाधिशत् अथेन्द्रजिन्महासरैर्वरस्त्रसंप्रयोजितैः ततक्षवानरोत्तमं न साचकद्विचालने अथस्त्रमुत्तमं विधेयुर्योजसर्वदुःसहं स तेन ताडितो हरिर्व्यचिन्तयन् निराकुलहम् मया वरा विलङ्घितान्यनेकसस्वयम्भुवः समाननीय एव मे ततोऽत्र मानयाम्यहम् इमे च कुर्युजत्रकं प्रकृष्टरक्षसां गणाः इति गलक्ष्यमेव मे स रावणश्च दृश्यते इदं समिक्षबद्धवस्थितं कपीन्द्रमासुते बबन्धुरन्यपातकर्जगाम चास्त्रमस्य तत् अतः प्रहृह्यतं कपिं समीपमानयाश्च ते निशाचरेश्वरस्य तं सपृष्टवांश्च रावणः कपे कुतोऽसि कस्य वा किमर्थमीदृशं कृतम् इति रतस्य चावदत् प्रणम्य राममीश्वरम् अवैहि दूतमागतं दुरन्तविक्रमस्य मां रघुत्तमस्य मारुतिं कुलक्षये तवेश्वरं न चेत् प्रदास्यति त्वरन् रघुत्तमः प्रियं तदा सपुत्रमित्रबान्धवो विनाशमासु यास्यसि न रामबाणधारणे क्षमासुरेश्वर अपि विरिञ्च सर्वपूर्वकः किमुत्तमल्पसारकः
प्रकोपितस्य तस्य कः पुरस्थितौ क्षमो भवेत् सुरासुरोरगादिगे जगत्यचिन्त्यकर्मणः इति ऋते वदोद्यतं न्यवारयद्विभीषणः सपुच्छदाहकर्मणि न्ययोजयन् निसाचरान् अथस्य वस्त्रसञ्चये पिधाय पुच्छमग्नये ददुर्ददाहनस्य तन्मरुत्सखो हुतासनः ममर्ष सर्वचेष्टितं स रक्षसां निरामयः बलोदतश्च कौतुकप्रदुग्धमेव ताम्बुरीं ददाह च किलाम्बुरीं सपुच्छगेन वह्निना कृतिस्तु विश्वकर्मणोऽप्यदाह्यतस्य तेजसा सुवर्णरत्नकारितां स राक्षसोत्तमैः सह प्रदह्य सर्वतः पुरीं मुदान्वितो जगर्जस स रावणं सपुत्रकं तृणोपमं विधाय च तयोः प्रपश्यतो पुरीं विधाय भस्मसाध्ययौ विलङ्घ्य चार्णवं पुनः स्वजातिभिः प्रपूजितः प्रभक्षवानरेशतर्मधुप्रभुं समेयिवान् रामं सुरेश्वरमगण्यगुणाभिरामं सम्प्राप्य सर्वकपिवीरवरैः समेतः चूडामणिं भवनजः पदयोर्निधाय सर्वाङ्गकैः प्रणतिमस्य चकार भक्त्या रामोऽपि नान्यदनुदातुममुष्य योग्यम् अत्यन्तभक्तिभरितस्य विलक्ष किञ्चित् स्वात्मप्रदानमधिकं पवनात्मजस्य कुर्वन् समाश्लिषदमुं परमाभि तुष्टः इति श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचिते श्रीमन्महाभारततात्पर्यनिर्णये सप्तमोऽध्यायः श्रीकृष्णार्पणमस्तु।